व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने स्वरूपाणामेकशेषेक विभक्तौ इति सूत्रस्य व्याख्यानं सञ्जातम्। अद्य वृद्धो यूना तल्लक्षणश्चेदेव विशेषः इति सूत्रस्य व्याख्यानं वर्तते। एतदपि सूत्रम् एकशेष विधायकं भवति। एकशेष विधायकानि यानि सूत्राणि सन्ति एतेषां समेषां सूत्राणां तत्र नियमसूत्रत्वेन गणना भवति। यतोहि एतानि सूत्राणि कस्यचित् अपूर्वस्य विधानं न कुर्वन्ति, अपितु प्राप्तेषु या अथवा प्राप्तयोः तत्र एकं विहाय अन्यस्य लोपं कुर्वन्ति। किन्तु विधानम् अत्र तु एकः शिष्यते, एक एव शिष्यते, नान्ये या नान्यः एवं रूपेण एतस्य एव कारेण। सामान्य रूपेण तु नियमसूत्रता भवति, किन्तु अर्थतः विधिसूत्रतापि कदाचित् आगच्छति। एक एव शिष्यते अर्थात् अन्ये लुप्यन्ते। तेषाम् अन्येषां लोपविधायकं किमपि अन्यत् सूत्रं नास्ति। एतानि एव एकशेषबोधकानि सूत्राणि तस्य तेषां वा लोपं कुर्वन्ति इति कृत्वा लोपविधायकत्वेन एतेषां विधिसूत्रं कदाचित् सिद्ध्यति। भाष्यकारः सामान्यरूपेण तत्र एकशेषविषये व्यक्तिपक्षे अथवा यदा तन्त्रं न स्वीक्रियते तस्मिन् पक्षे एकशेषपक्षं स्वीकरोति, कदाचित् प्रत्याख्यात्यपि। किन्तु भाष्यानुसारेण यद् व्याख्यानम् अवलोक्यते तद् वस्तुतः भाष्यकारः तत्र एकशेषपक्षं स्वीकृत्येव कदाचित् पक्षान्तरे तथा स्थितिः भवितुमर्हेत्, किन्तु एकतरपक्षेण लक्ष्यसिद्धौ पक्षान्तरेण दोषदानम् अनुचितम् इति मत्वा एतानि सूत्राणि सामान्यतया प्रत्याख्यातानि न भवन्ति इति वक्तुं शक्यते। वृद्धो यूना तल्लक्षणश्चेदेव विशेषः इति सूत्रस्य किं तात्पर्यम्? अत्र वृद्धशब्दः तत्र त्रिषु स्थानेषु प्रयुज्यते। तत्र वृद्धशब्दः वयसि विषये, वयसा कश्चन वृद्धा भवति, कश्चित् युवा भवति, कश्चित् शिशुः भवति, प्रौढो वा भवति, अथवा वृद्धविषये एतस्य प्रयोगः भवति। यस्याचामस्तद्वृद्धमिति वृद्धसंज्ञापि भवति, तस्मिन् विषयेपि वृद्ध इति प्रयोगः भवति।
एवमेव अन्यत्रापि सापेक्षतयापि वृद्धता भवति। वृद्ध इति पदेन तत्र युवेतरः कश्चन तत्र 60-वर्षीयः 70-वर्षीयः 80-वर्षीयः एव रूपेण तथापि अनुभवति वयसि। किन्तु यदा वृद्धसंज्ञा विषय उच्यते तर्हि तस्मिन् विषये वृद्ध इति पदेन यस्याचामादिस् वृद्धिस्तद्वृद्धम् इति रूपेण तत्र वृद्धसंज्ञा कृता वर्तते। सापेक्षतयापि वृद्धता भवति। यदा कश्चन 20-वर्षीयः कश्चन 18-वर्षीयः 18-वर्षीयात् सः 20-वर्षीयः वृद्धः भवति, तो सापेक्षत्वेनापि वृद्धता भवति। अत्र वृद्धपदेन कस्य ग्रहणम् इति जिज्ञासा भवति। एतस्मिन् विषये कैयटेन उक्तम् भ्रातृपितरौ स्वश्रीधृतृभ्याम् इति सूत्रे। यद्यत् तस्मिन् व्याख्यानविषये तस्य चर्चा भविष्यति, किन्तु तथापि अत्र यतोहि सूत्रस्य व्याख्यानमिति कृत्वा कृत्यते तत्र कैयटः कथयति यत् पूर्वाचार्यकृते व्याकरणे अपत्यम् अन्तर्हितं वृद्धम् इति पौत्रप्रभृतेः अपत्यस्य वृद्धसंज्ञा कृता। अर्थात पौत्रप्रभृतेः अपत्यस्य अर्थात यः मुख्यः जनः तस्य यत् अनन्तरापत्यम् यच्च गोत्रापत्यम् पौत्रप्रभृति गोत्रमिति कृत्वा पौत्रः गोत्रप्रत्ययः भवति, गोत्रापत्यं भवति। एवं यः मुख्यः पुमान् सोऽपि वृद्धसंज्ञकः, यः अनन्तरापत्यं सोऽपि वृद्धसंज्ञकः, यश्च गोत्रापत्यं सोऽपि वृद्धसंज्ञकः। अतएव प्रभृति इत्युक्तं पौत्रप्रभृति। फलतः अत्र एतेषां वृद्धसंज्ञा भवति। तस्यैव वृद्धस्य अत्र वृद्धयूना इति सूत्रे ग्रहणं वर्तते। जीवति वंशे युवा इति सूत्रेण युवसंज्ञा कृता वर्तते। अतः युवप्रत्ययान्तः अत्र यूना इति शब्देन लक्ष्यते। अतएव तल्लक्षणः चेत् तल्लक्षणः इत्यस्य किं तात्पर्यम्? तल्लक्षणः इत्यनेन कस्य ग्रहणं भवति? तो सः गोत्रप्रत्ययः युवप्रत्ययश्च लक्षणं निमित्तं यस्य इति तल्लक्षणः। अर्थात गोत्रप्रत्ययः गोत्रप्रत्यय इत्यस्य तात्पर्यं गोत्रप्रत्ययान्तः पौत्रप्रतिगोत्रम्। यथा गर्गस्य गोत्रापत्यं गार्ग्यः, तो एवं रूपेण गोत्रापत्य युवापत्य। तो गोत्रप्रत्ययान्तः यः भवेत् तो गोत्रप्रत्ययः युवप्रत्ययः, तो सः गोत्रप्रत्ययः युवप्रत्ययः लक्षणं निमित्तं यस्य, अर्थात् सः शब्दः यस्य एकशेषः क्रियते तत्र एकः गोत्रप्रत्ययान्तः अपरश्च युवप्रत्ययान्तः भवेत् चेत्
तयोर्मध्ये एव एकशेष विधानं क्रियते अन्यत्र न क्रियते इति तात्पर्यः। तत्र तल्लक्षणः युवः यूना सह चेत् चेत् इत्यत्र यदि इत्यर्थे चेत् इति शब्दः। वृद्धो यूना सह कथितः वृद्धः एव शिष्यते। एतदपि अत्र अवलोकनीयं भवति। स्वरूपाणाम् शेष विभक्तौ अत्र एक विभक्तौ एक शेषः इत्यस्य अनुवृत्तिरत्रापि भवति। स्वरूपाणाम् एक शेष विभक्तौ एक विभक्तौ इत्यस्यापि अनुवृत्तिर्भवति। एवमेव एक शेषः इत्यस्य तु अनुवृत्तिर्भवत्येव सर्वत्र। तेन एतस्य सूत्रस्य अर्थः निष्पद्यते यत् यूना सह उक्तौ गोत्रं शिष्यते। युव गोत्र युव प्रत्यांत मात्र कृतं चेत् तयोः कृत्स्नं वैरूप्यं स्यात्। विशेषः इत्यस्य वैरूप्यम् इत्यर्थः। अर्थात यद वैरूप्यम उभयोः दृश्यते तत् प्रकृतिकृतं न भवेत् अपितु प्रत्ययकृतं भवेत्। यह विशेषः तल्लक्षणः अर्थात गोत्र प्रत्ययकृतः यु प्रत्ययकृतः तत्र विशेषः स्यात्। प्रकृतौ समान रूपता स्यात् इति तात्पर्यम्। यथा उदाहरणं भवति गार्ग्यश्च गार्ग्यायणश्च। अत्र गर्गस्य गोत्रापत्यं गार्ग्यः गर्गस्य युवापत्यं गार्ग्यायणः। ययोः सूत्रेण अत्र गोत्र प्रत्यांतात् गार्ग्य शब्दात् तत्र फक् प्रत्यय कृते सति अत्र गार्ग्यायणः इति रूपं सिद्ध्यति। येन गार्ग्यस्य गार्ग्यायणस्य यत्र पश्यति तावत् अत्र प्रकृतेः भेदः नास्ति। गर्ग इति प्रकृतिः गार्ग्य इति शब्देः अपि वर्तते, गार्ग्यायण इति शब्देऽपि वर्तते। अतः तयोर्भेदः नास्ति, किन्तु एकत्र गोत्र प्रत्ययकृत भेदः गार्ग्यः इत्यत्र, एकत्र यु प्रत्ययकृत भेदः गार्ग्यायणः इत्यत्र। फलतः तल्लक्षणश्चेदे विशेषः। अत्र विशेषः वैरूप्यं तल्लक्षणः अर्थात प्रत्यय तत्र गोत्र प्रत्ययेन तत्र वैलक्षण्यं वर्तते, यु प्रत्ययेन तत्र वैलक्षण्यं वर्तते। अतः उभयोः अत्र यः वृद्धः नाम गोत्र प्रत्ययन्तः सः शिष्यते। तेन अत्र गार्ग्यौ इति भवति गार्ग्यस्य गार्ग्यायणस्य इत्यत्र। चेत् अत्र वृद्धः इति शब्दस्य ग्रहणं न क्रियते तर्हि गर्गश्च गार्ग्यायणश्च अत्रापि एकशेषः स्यात्। अतः वृद्ध इति शब्दस्य विधानं क्रियते। चेत् यूना इति शब्दस्य अत्र न विचारः स्यात् तर्हि गर्गश्च गार्ग्यश्च अत्रापि एकशेषः स्यात्। तो एतेषु स्थलेषु एकशेषः न भवेन्नाम अस्मात् हेतोः अत्र वृद्ध इति शब्दस्यापि सूत्रे उल्लेखः, यूना इति शब्दस्यापि उल्लेखः। तल्लक्षणः इति न भवेत् चेत् तर्हि भागवित्तिश्च भागवित्तिकौ वित्तिकश्च अत्रापि दोषः भवति। भागवित्ति शब्दः तद् भागवित्तस्य गोत्रापत्यं भागवित्ति अत इय इति सूत्रेण अत्र इय प्रत्ययः। भागवित्ते सौवीरस्य अपत्यं युवा कुत्सितः भागवित्तिकः। अत्र एकं सूत्रं वर्तते वृद्धाठक् सौवीरेषु। अनेन अत्र ठक् प्रत्ययः अनन्तरं तस्य को इति आदेशः भवति, तेन भागवित्तिकः इति भवति। अत्र वैरूप्यं तु वर्तते, किन्तु भागवित्तिः इत्यत्र गोत्र प्रत्ययकृत वैरूप्यं वर्तते, किन्तु भागवित्तिकः इत्यत्र युव प्रत्ययकृतं वैरूप्यं नास्ति।
अपि तु ठक् प्रत्यय कृतं वैरूप्यं विद्यते, फलतः अत्र एकशेषः न भवति। एवम् अत्र विचार एवमेव तत्र वैरूप्य विषय कृत्स्नं वैरूप्यम् अर्थात तयोः यद् वैरूप्यं वर्तते तत् प्रत्ययकृतं कृत्स्नं वैरूप्यं भवेत्। कृत्स्नम् इति चेदुच्यते गार्ग्यश्च वात्स्यायनश्च गार्ग्यवात्स्यायनौ अत्रापि तत्र एकशेषः। अत्र प्रकृतिकृतवैरूप्यं वर्तते, प्रत्ययकृतं वैरूप्यं नास्ति इति कृत्वा अत्रापि एकशेषः न भवति। एवं रीत्या एतस्य सूत्रस्य व्याख्यानं भवति। अत्र भाष्यकारः तस्मिन् विषये विचारयति यत् शास्त्रे उभयगतिरिह भवति इति कश्चन नियमः। तेन वृद्धशब्देन यथा पौत्रप्रवृत्तिवृद्धिसंज्ञं भवति इत्यस्य ग्रहणं क्रियते, तथैव वयोवाचिनापि वृद्धशब्दस्य युवशब्दस्य ग्रहणं कृतं भवेत्। का हानिः? अत्रोच्यते चेत् अत्र वयः कृतं वैरूप्यम् अत्र गृह्येत, यः स्वरूपं गृह्येत, तर्हि अजश्च वर्करश्च अश्वश्च किशोरश्च उष्टश्च करभश्च। अत्र अज शब्दः प्रौढस्य छागस्य बोधकः, वर्कर शब्दश्च यूनः छागस्य बोधकः। अधुना वर्कर इति शब्दः एव लोके बकरा इति शब्दे प्रयुज्यते। बकरा इति शब्दः वर्कर शब्दस्यैव तत्र तत्सम शब्दः वर्तते। तो अजश्च वर्करश्च अज इति शब्देन वृद्धस्य छागस्य ग्रहणम् अजस्य, एवमेव वर्कर इति शब्देन यूनः छागस्य ग्रहणम्। फलतः अत्र अजश्च वर्करश्च इति विषये एकशेषे सति अजौ इति रूपं कथं न भवति। एवं अश्वश्च किशोरश्च, अश्वः यः प्रौढः वर्तते सः अश्वः, यश्च तत्र किशोरः लघुवयस्कः यः अश्वः सः किशोर इति पदेन उच्यते। अनयोः अपि वयसः कृतवैलक्षण्यं वर्तते। फलतः अत्रापि एकशेषः भवेत्। उष्टश्च करभश्च, उष्ट इति शब्देन वृद्धस्य उष्टस्य ग्रहणं, करभ इति पदेन तत्र लघुवयस्कस्य उष्टस्य ग्रहणम्। अत्र अपि एकशेषे सति उष्ट्रौ इति रूपं कथं न भवति इति प्रश्नः। यदा शास्त्रे उभयगति भवति तदा अत्रापि स्यात्। एतस्य समाधानं वदति भाष्यकारः, तल्लक्षणश्चेदे विशेष इत्युच्यते, न चात्र तल्लक्षण एव विशेषः। अर्थात अत्र वृद्ध इति पदेन पारिभाषिक वृद्ध शब्दः गृह्यते, युव शब्दोपि तादृशः पारिभाषिक एव गृह्यते। अपत्य प्रभृति वृद्धम इति वृद्ध संज्ञा भवति, यथा गोत्र संज्ञा भवति तथा वृद्ध संज्ञा भवति। पूर्व वैयाकरणाः तत्र वृद्ध संज्ञा अपत्य प्रभृतीनां तत्र कृता वर्तते। एवमेव तत्र युव संज्ञापि भवति, जीवति तु वंशे युवा इति सूत्रेण। किन्तु अत्र
वैलक्षण्यं यद्भवति तत् प्रकृतिकृत वैलक्षण्यं नास्ति, अपितु प्रत्ययकृतं वैलक्षण्यं भवेत् चेत् विशेषः तल्लक्षणश्चेदि विषये सः विशेषः तल्लक्षणः स्यात्। तल्लक्षण अर्थात वृद्ध प्रत्ययान्तः युव प्रत्ययान्तः यह शब्द तत्रैव वैलक्षण्यं तादृशः स्यात्। तादृशं वैलक्षण्यमत्र नास्ति इति कृत्वा अत्र एकशेषं विधानं न भवति। एतस्य समाधानस्य विषयेपि कश्चन आक्षेपः भवति। तल्लक्षण एव विशेषः यत् समानायाम् आकृतौ शब्दभेदः, अर्थात समानायाम् आकृतौ शब्दभेदः यत्र भवति तल्लक्षणस्य विशेषः भवति। अत्र तु समान आकृतिर्नास्ति, यथा गार्ग्यश्च गार्ग्यायणश्च अत्र प्रकृतिकृत समानत्वम् आकृतौ वर्तते। अस्मात् धेतोः तत्र तल्लक्षणस्य यदि विशेष्य तस्य सब स्वरूपं भवितुमर्हति। अत्र कृतम्, अत्र तु तत्र वृद्ध इत्यनेन अधिकवय विशिष्टः, युव इत्यनेन तदपेक्षया न्यूनवयो विशिष्टः एवरूपेण ज्ञाने सति तत्र तु एकशेषस्य विधानं भवितुमर्हति। अत्र अतएव एतस्य समाधानं यथा अस्माभिः पूर्वोक्तं भ्रातृपुत्रो सुहृद्रव्याम् इत्येव कृतं वर्तते। अतः इयं जिज्ञासा प्रश्नो वा अनुत्तरितः एव अत्र भाष्यकारेण त्यक्तः। एतस्य समाधानम् अगर यतोहि एवं भूतः एव प्रश्नः एतस्य अनन्तरं यानि सूत्राणि तत्रापि एतादृशी जिज्ञासा प्रश्नो उत्थापितः। एतेषां समेषां प्रश्नानां समाधानं भ्रातृपुत्रो स्वश्रुतिभिर्भ्याम् इति सूत्रे व्याख्यानावसरे विहितं वर्तते। अतएव भाष्यकारः एतस्य किमपि उत्तरं समाधानं वा न प्रस्तुतवान्, किन्तु समाधानं तदेव। अत्र वैलक्षण्यं प्रत्ययकृतम् अन्यकृतं वा न गृह्यते, अपितु गोत्र प्रत्यांतकृतं यो प्रत्यांतकृतं यद् वैलक्षण्यं तदेव गृह्यते। अतः तल्लक्षणश्चेदेव विशेषः इत्यस्य असंघटकत्वात् या असंघटनात् अत्र एकशेषः न प्रभवति इति समाधानं जायते। अनन्तरं सूत्रं वर्तते स्त्री पुंवच्च, अर्थात यत्र स्त्री शब्दः स्त्री प्रत्ययान्तः शब्दः वर्तते, पुल्लिङ्गः शब्दः वर्तते, तत्र अत्रापि स्त्री वृद्धा भवेत्, अथ च युवान् तत्र युवा पुरुषः भवेत्। अनयोः मध्ये तत्र वृद्धा स्त्री शिष्यते, तस्य च पुंवद्भावः भवति इति सूत्रस्य तात्पर्यम्। एतस्य सूत्रस्य वृत्तिरत्र यूना सहोक्तौ वृद्धा स्त्री शिष्यते तदर्थश्च पुंवत्। एतस्य प्रयोगः भवति गार्गी च गार्ग्यायणौ च इति गर्गाः। एवं रूपेण एतस्य स्वरूपं भवति। तत्र बहुवचनं यतोहि गार्गी इति एक वचनान्तः शब्दः, गार्गणि द्विवचनान्तः शब्दः आहत्य तत्र बहुत्वं सिद्ध्यति इति कृत्वा गर्गा इति बहुवचनम्। अत्र यतोहि अत्र पुंवद्भावः भवति, अतः अत्र गार्ग्य
यतो हि गार्गी च गार्ग्याणौ च अत्र गार्ग इति शब्दः सिद्ध्यति। तत्र स्त्रियाम् इत्यनुवर्तमाने अयोषित सूत्राणि यकारस्य य इत्यस्य लुक् भवति, तेन गर्ग इति शब्दः सिद्ध्यति। बहुतविवक्षायां जसि कृते सति गर्गाः इति रूपं जायते। वृद्ध्यो यूनात् तल्लक्षणश्चेदे विशेषः इति सम्पूर्णं सूत्रम् अत्र अनुवर्तते स्त्री पुंवच्चे इति सूत्रे। अतएव एतस्य स्वरूपं सिद्ध्यति। अत्रापि कश्चन विचारः। भाष्यकारात्र आक्षिपति इदं सर्वेष्वेव स्त्रीग्रहणेषु विचार्यते। स्त्रीग्रहणेषु स्त्री प्रत्ययग्रहणं वा स्यात्, स्त्र्यर्थग्रहणं वा, स्त्री शब्दग्रहणं वा। यतो हि केवलं स्त्री पुंवच्च इति सूत्रे केवलं स्त्री इति शब्दः लिखितः वर्तते। अत्र स्त्री सामान्यस्य शब्दस्य कथनात् अत्र विकल्पाः भवन्ति। इदं सर्वेष्वेव स्त्रीग्रहणेषु विचार्यते। यतो हि सर्वेपि अत्र स्त्रीग्रहणाः ये तत्र विचाराः सन्ति सर्वत्र तेषां समेषाम् अत्र प्राप्तिर्भवति। तत्र स्त्रीग्रहणेषु अत्र पुंवद्भावः भवति। स्त्रीग्रहणेषु स्त्री प्रत्ययग्रहणं वा स्यात्, केवलं स्त्री प्रत्ययान्तस्य ग्रहणं भवेत्, अथवा स्त्र्यर्थस्य ग्रहणं भवति, अथवा स्त्री शब्दस्यैव केवलं ग्रहणं भवति। अत्र स्त्री इति पदेन कस्य ग्रहणं करणीयं? स्त्री प्रत्ययान्तस्य ग्रहणं करणीयं, स्त्र्यर्थस्य ग्रहणं करणीयं, स्त्री शब्दस्य वा ग्रहणं करणीयम् इति प्रश्नः भवति। भाष्यकारः कथयति किं चाहतः अनेन किं कस्यापि ग्रहणं वा भवेत्, अथवा कस्य ग्रहणे वा कः दोषः कश्च गुणः इत्यपि विचारः भवितुमर्हति। तत्र क्रमशः विचारः प्रवर्तते। यदि प्रत्ययग्रहणं वा शब्दग्रहणं वा गार्गी च गार्ग्याणौ च इति गर्गाः केन यः शब्दो न श्रूयते अस्त्रियाम् इति हि लुगुच्यते। ये च गार्गी च गार्ग्याणौ च इति गर्गान् पश्य तस्मात् च सोनापुंस इति नत्वं न प्राप्नोति अथार्थ ग्रहणं दोषो न भवति। यदि प्रत्ययग्रहणं वा स्त्री शब्दग्रहणं वा क्रियते तत्र दोषः दीयते। स्त्र्यर्थग्रहणस्य तात्पर्यं किम्? यतो हि मुख्यतया विकल्पद्वयमेव, स्त्री प्रत्ययग्रहणं, स्त्र्यर्थग्रहणं। स्त्री शब्दग्रहण विषये तु यदा अनयोः ग्रहणं न स्यात् तदा स्त्री शब्दस्य ग्रहणं स्यात्। किन्तु स्त्री शब्दग्रहणस्य विषये तादृशी स्थितिर्न भवितुमर्हति इति कृत्वा अत्र केवलं सम्प्राप्तत्वात् स्त्री शब्दग्रहणम् इति विकल्पः तत्र दत्तः वर्तते। फलतः मुख्य विकल्पद्वयं यत्र विचारः भाष्यकारेण कृतः वर्तते स च प्रथमः विकल्पः स्त्री प्रत्ययग्रहणं, द्वितीयः विकल्पः स्त्र्यर्थग्रहणम्। अतएव शब्दग्रहणस्यापि अत्र ग्रहणं कृतं वर्तते। अतएव प्रश्नः यदि प्रत्ययग्रहणं वा शब्दग्रहणं वा गार्गी च गार्ग्याणौ च इति प्रथमः प्रयोगः। गार्गी च गार्ग्याणौ च इति गर्गाः एवं रूपेण अत्र एकशेषः भवति।
गार्गी इति गोत्र प्रत्यान्तः, गार्ग्याणः इति अत्र युव प्रत्ययान्तः, वृद्धो यूनात् लक्षणश्चेदे विशेषः इति संपूर्णं सूत्रम् अनुवर्तते यथा पूर्वमस्माभिः उक्तम्। अत्र गर्गाः इति भवति, प्रश्नः भवति अत्र गर्गाः इति उच्यते, गार्ग्याः इति कथनीयं वा? कथमत्र गर्गाः इति प्राप्तिः भवति? उच्यते अस्त्रियाम् इति लुगुच्यते, अस्त्रियाम् इति सूत्रेण यय प्रत्ययस्य लुकि सति गर्गाः इति भवति। यतोहि अत्र पुंवद्भावः भवति, पुंवद्भावे सति अस्त्रियाम् इति सूत्रेण बहुत्वविवक्षायाम् अस्त्रियाम् इति सूत्रेण यय प्रत्ययस्य लोपः क्रियते, लुक् भवति। तो लुकः सत्त्वात् अत्र यकारस्य श्रवणं न भवति, अतः गर्गाः भवति। इह च गार्गी च गार्ग्याणौ च गर्गान् पश्य इत्यत्रापि एकः दोषः भवति। कः दोषः? यतोहि गर्ग शब्दः अत्र स्त्री प्रत्ययान्तः, गार्गी इति शब्दस्य हेतुः गार्गी शिष्यते, यूना सह उक्ता वृद्धा स्त्री शिष्यते, वृद्धा वृद्ध प्रत्यान्ता स्त्री, तो गार्गी इति वृद्ध प्रत्यान्ता स्त्री स्त्रीलिंगः शब्दः वर्तते। स एव अत्र तस्य विशेषः स्यात्। पुंवद्भावे सति अत्र स्त्रीत्वं तु वर्तते एव इति कृत्वा तस्मात् सोनापुंसितेन शसः सकारस्य नत्वं न स्यात्, किन्तु अत्र नत्वं वर्तते, तस्मात् सोनापुंसि नत्वं न प्राप्नोति। अयं दोषः स्त्री प्रत्ययग्रहण विषये। अतः स्त्र्यर्थग्रहणं करणीयम्। यदा स्त्र्यर्थग्रहणं क्रियते तर्हि शब्दः पुल्लिङ्गः, अर्थः तत्र स्त्री वर्तते इति कृत्वा अत्र दोषः न भवति। एवं समाधानम् अत्र उच्यते, यथा न दोषस्तथास्तु। अर्थात् अत्र स्त्री प्रत्ययान्तस्य ग्रहणं न भवतु, अपितु स्त्र्यर्थस्य ग्रहणं भवतु। अतः स्त्री शब्देन स्त्र्यर्थस्य ग्रहणं क्रियते। पुनः प्रश्नः भवति, यः प्रश्नः वृद्धियूनात् लक्षणश्चेदे विशेषः इति सूत्रे उत्थापितः, स एव प्रश्नः अत्रापि उच्यते। इह कस्मात् न भवति? अजा च वर्करश्च, वडवा च किशोरश्च, उष्ट्री च गर्भश्च। अजत्व जाति विशिष्टा अज, वडवत्व जाति विशिष्टा स्त्री वडवा, अथवा तत्र अश्वत्व जाति विशिष्टा स्त्री, अत्र अश्व इति शब्दस्य वडवा इति आदेशः भवति। अतएव स्त्री वडवा उच्यते, अश्वा इति नोच्यते। किशोरश्च, उष्ट्री च गर्भश्च, उष्ट्रत्व जाति विशिष्टा स्त्री उष्ट्री। यतोहि अत्र वृद्ध यूना तलक्षणश्चेदे विशेष इति संपूर्णं सूत्रम् अनुवर्तते। तेन यथा तत्र दोषः अजश्च वर्करश्च इति उभयोः पुल्लिङ्गयोः आदाय वर्तते, तथैव अत्र एकः शब्दः स्त्रीलिङ्गः अपरश्च पुल्लिङ्गः, तयोरादाय अत्र प्रश्नः। तौ आदाय प्रश्न। अजा च वर्करश्च, वडवा च किशोरश्च, उष्ट्री च गर्भश्च। एवं अत्र कथम एक शेषः न प्रवर्तते? अत्रापि उच्यते तल्लक्षणश्चेदे विशेष इत्युच्यते। अर्थात् वृद्धियूनात् तल्लक्षणश्चेदे विशेष इति संपूर्णं सूत्रं वर्तते। वैलक्षण्य अत्र तल्लक्षणः नास्ति। अत्रापि प्रकृतकृत वैरूप्यम्
तत्र वर्तते। वैरूप्यं चात्र युव प्रत्ययकृतं गोत्र प्रत्ययकृतं विवक्षितमस्ति। तन्नास्ति इति कृत्वा अत्र एतसूत्रस्य प्रवृत्तिर्न भवति। तत्रापि उच्यते तल्लक्षणस्य विशेषे इत्युच्यते न चात्र तल्लक्षणे विशेषः। एवं समाधानं विहितम्। अग्रे उच्यते तल्लक्षणे एव विशेषः यत् समानायाम् आकृतौ शब्दभेदः। तल्लक्षणे विशेषः तल्लक्षण विशेषः इत्यस्य तत्र हेतुता तत्रैव सिद्ध्यति यत् समाना आकृतिः भवति। समानायाम् आकृतौ शब्दभेदः तत्र वैलक्षण्यं तथा क्रियते। अतः तु भिन्नाकृतिः वर्तते। भिन्नाकृति विषये तल्लक्षण इति व्यवहारः नास्ति इति कृत्वा अत्र न दोषः कथनीयः। एवं रूपेण पुनः प्रश्न उत्थापितः यस्मिन् विषये पूर्वं चर्चा कृता आसीत्। अधुना अपरं सूत्रं वर्तते एकशेषबोधकं पुमान् स्त्रिया। पुमान् स्त्रिया इत्यस्यापि सूत्रस्य तथैव विचारः वर्तते। यथा एवं किमपि वाक्यं वर्तते स्त्रिया सह उक्तौ पुमान् शिष्यते तल्लक्षण एव विशेषश्चेत् इति सूत्रस्य वृत्ति। प्रयोगस्य वर्तते हंसी च हंसश्च इति हंसौ। अत्र हंसी इति स्त्रीलिंगः शब्दः, हंसः इति पुल्लिंगः शब्दः। तो उभयोः हंसी च हंसश्च इत्युक्तौ अत्र पुमान् स्त्री इति सूत्रेण अत्र पुमान् शिष्यते, अतः हंस शब्दः शिष्यते। तेन द्वितीयविवक्षायां द्विवचनस्य विधाने सति हंसो इति रूपं निष्पद्यते। अत्रापि वैलक्षण्यं यद् वर्तते तत्र अत्रापि यद् वैरूप्यं तत्र कथं वर्तते पुंस्त्वत्व स्त्रीत्व मात्रकृत वैरूप्यम् अत्र विलक्षणं वर्तते। पुंस्त्व स्त्रीत्व मात्रकृत वैरूप्यं सः स्त्रीत्वं पुंस्त्वं वा लक्षणं वैरूप्यकारकं वर्तते यस्मिन् तत्र अत्र विशेषः स्त्रीत्व पुंस्त्व मात्रकृत वैरूप्यम् अत्र गृह्यते। यतोहि अस्य स्त्री पुंवत् इति सूत्रेपि तथैव आसीत्। तत्रापि स्त्रीत्वकृत वैरूप्यं पुंकृत वैरूप्यं पुमान् स्त्रिया इति तथैव अत्र वर्तते। तथैव अत्रापि स्वीकरणीयम्। अतएव हंसश्च हंसी च इत्यत्र अतएव अत्र स्वरूपाणाम् एकशेष एक विभक्ति सूत्रेण अत्र एक शेषः न भवति। लिंगकृत वैरूप्यस्य तत्र सत्त्वात् स्त्रीत्व पुंस्त्वकृत वैरूप्यादेव स्वरूपाणाम् एकशेष विभक्ति सूत्रस्य प्राप्तिर्न भवति। यद्यपि अत्र इयं स्थितिः यथा मातृशब्दः जननीवाची सौ स्त्रीलिंगः प्रमातृवाची यः मातृशब्दः सः पुल्लिंगः जननीवाचक परिक्षेत्रवाचकयोः मातृशब्दयोः अत्र अनेन एकशेषस्य कथम् अत्र एकशेषः न भवति। एतस्य किम् उत्तरं स्यात्? यतोहि अत्रापि वैरूप्यं स्त्रीत्व पुंकृत वैरूप्यं वर्तते इति कृत्वा यथा हंसश्च हंसी च हंसश्च इति स्थितिः तथैव माता च
माता च इत्यत्रापि भवेन्नाम। तत्र एतस्य उत्तरं भवति यतोहि अत्र स्वरूपाणामेषेषु विभक्तो इति सूत्रस्यापि अनुवृत्तिर्भवति एतेषु सूत्रेषु। तो विभक्तौ यानि स्वरूपाण्येव दृष्टानि इति स्थिति अत्रापि लभ्यते। फलतः औजसादिषु वैरूप्यस्य दर्शनात् अत्र अनेन सूत्रेणापि एकशेषः न भवति। एतस्य समाधानं जायते। अत्र भाष्यकारः किं विचारयति, कीदृशं व्याख्यानं भाष्यकारस्य वर्तते इति तावत् विचार्यते। इह कस्मान्न भवति हंसश्च वरटा च कच्छपश्च दुलिश्च ऋष्यश्च लोहिच्चेति। हंसश्च वरटा च, हंस शब्देन हर्ष, वरट शब्देन तत्र हंसी इत्यस्य ग्रहणं। वरटा वरटा तपस्विनी वरटा इति प्रयोगः नैषधकार्येण वरटा तपस्विनी एवं रूपेण तत्र दत्तं वर्तते। प्रयोगं तत्प्रयोगः दत्तः वर्तते। तो हंसश्च वरटा च कच्छपश्च दुलिश्च एवमेव तत्र कच्छपस्य स्त्रियः कृते दुलिः इति प्रयोगः भवति। ऋष्यश्च रोहिच्च, ऋष्य इति शब्दः मृगविशेषस्य अभिवाचकः वर्तते। रोहिच्च इति कहते तस्य स्त्री रोहित इत्यस्य वाचिका भवति। तत्र एव रोहित इति शब्दः तस्य वाचिका भवति। तो ऋष्यश्च रोहिच्च अत्रापि एकशेषः करणीयः। यतोहि अत्रापि यद वैरूप्यं नहीं एवं नास्ति, तो वैरूप्य विषये चर्चा नास्ति। सामान्येन प्रश्नः कथमत्र एकशेषः न भवति। एकः शब्दः पुल्लिङ्गः एकश्च स्त्रीलिङ्गः। उभावपि शब्दौ हंसत्व जातिवाचकस्यैव व्यक्तिविशेषस्य बोधको वर्तेते। हंसश्च वरटा च तथैव स्त्री कश्यपश्च दुलिश्च ऋष्यश्च लोहिच्च इत्यत्रापि विद्यते। अतः अत्रापि एकशेषः विधातव्यः इति प्रश्नः। उत्तरं किमस्य वर्तते, तल्लक्षणश्चेदेव विशेष इत्युच्यते। अत्रापि तल्लक्षणः नास्ति। तल्लक्षणः अर्थात् वैरूप्यं, तल्लक्षणः वैरूप्यं स्यात्। तादृशं वैरूप्यम् अत्र नास्ति। अत्र तु प्रकृतिकृत वैरूप्यं विद्यते। पुंस्त स्त्रीत्वकृत वैरूप्यं नास्ति। कच्छपश्च दुलिश्च इति उभयोरपि चेत् कच्छपश्च कच्छपी च इति भवेत्, हंसश्च हंसी च इति भवेत्, ऋष्यश्च ऋषी च इति भवेत्। तदा पुमान् स्त्री इति सूत्रेण अत्र एकशेषस्य अतएव विचार्यैव एते प्रयोगः अत्र उपस्थापितः भगवता भाष्यकारेण। हंसश्च वरटाच कच्छपश्च दुलिश्च ऋष्यश्च रोहिच्च। अत्र वैरूप्यम् अस्ति, किन्तु प्रकृतिकृत वैरूप्यं मुख्यं वैरूप्यम्। अत्र स्त्रीत्वकृत पुंस्तकृत वैरूप्यं नास्ति। यद्यपि तदपि विद्यते इति वक्तुं शक्यते। यथा हंसश्च वरटा च, अत्र हंस शब्दः पुल्लिङ्गः, वरटा शब्दः स्त्रीलिङ्गः। तदपेक्षया प्रकृतिकृत वैरूप्यम् अधिकं वर्तते इति कृत्वा एतत्सूत्रस्य प्रवृत्तिर्न भवति। अतएव भाष्यकारेण समाधानं दत्तं, तल्लक्षणश्चेदेव विशेष इत्युच्यते। चेत्
तल्लक्षणः एव विशेषः एव कारेण अत्र, अर्थात अत्र एव कारेण तद व्यतिरिक्तस्य प्रकृतिकृत वैरूप्यस्य अत्र प्रतीतिर्भवति इति कृत्वा एतत् सूत्रस्य प्रवृत्तिर्न विजायते। एतदेव वैलक्षण्यमस्य। यद्यपि भाष्यकारः तथैव समाधादाति पुनरपि तल्लक्षण एव विशेषः यत् समानायाम् आकृतौ, अत्र तु भिन्नाकृतिः वर्तते न तु समानाकृतिः। फलतः तल्लक्षणः एव विशेषः इति यः हेतुः सः न प्रवर्तते इति समाधानम् अत्रापि भगवता भाष्यकारेण प्रयुक्तम्। तस्य समाधानं तु अत्र नोक्तं, केवलं प्रश्नः उत्थापितः। यथा पूर्वम् अस्माभिः उक्तम्, एतस्य उत्तरं भ्रातृपुत्रौ सुहृद्भ्याम् इति सूत्रस्य व्याख्याने भगवता भाष्यकारेण प्रदत्तं वर्तते। अत एव वृद्धयूना तलक्षणस्येदेव विशेषः इति सूत्रेऽपि सः प्रश्नः उत्थापितः। स्त्रीपुंवच्च इति सूत्रेऽपि उत्थापितः। पुमान् स्त्रियः इति सूत्रेऽपि उत्थापितः। प्रश्नः त्रिषु सूत्रेषु तथैव उत्थापितः। समाधानं तु न कृतं वर्तते। एतस्य उत्तरं तत्र भ्रातृपुत्रो सुहृद्भ्याम् इति सूत्रे भगवान् भाष्यकारः प्रयच्छति। एतस्य सूत्रस्यापि व्याख्यानम् अधुना समापतति। भ्रातृपुत्रौ स्वश्रीधृतृभ्याम्, अर्थात स्वश्रीधृतृभ्याम् सह उक्तौ भ्रातृपुत्रौ शिष्येते इति एतस्य सूत्रस्य अर्थः भवति। स्वश्रीधृतृभ्याम् सह उक्तौ क्रमात् भ्रातृपुत्रौ शिष्येते। यद्यपि एतस्य सूत्रस्य आवश्यकता न प्रतीयते, पुमान् स्त्रिया इति सूत्रेणैव अत्र एक शेषः स्यात्। यतो हि स्वस्त्री शब्दः द्विहितृ शब्दः, उभौ अपि शब्दौ नित्य स्त्रीलिङ्गौ वर्तेते। एवमेव भ्रातृ शब्दः पुत्र शब्दः नित्य पुल्लिङ्गौ भवतः। अतः अत्र भ्राता च स्वशा च पुत्रश्च दुहिता च इति विग्रहे पुमान् स्त्रिया इति सूत्रेणैव एकशेषः स्यात्। किम् एतस्य सूत्रस्य प्रयोजनम् इति शङ्कायाः अवकाशः भवति। समाधानम् अत्र किं स्यात्? समाधानम् एतस्य वर्तते यत् तत् तल्लक्षणश्चेदे विशेषः इत्येव। यतो हि तत्र स्त्रीत्वकृतं पुंस्त्वकृतं वैरूप्यं ग्रहणीयं भवति। अत्र तु प्रकृतिकृत वैरूप्यम् अधिकं भाषते। अस्माद् हेतोः अत्र पुमान् स्त्री इति सूत्रस्य प्राप्तिः न कथमपि भवितुमर्हति। फलतः तत्र एकदेश विधानाय भ्रातृपुत्रौ स्वश्रीधृतृभ्याम् इस सूत्रम् आवश्यकं भवति। यथा संख्यमनुदेशः समानाम् इति सूत्रम् अत्र प्रवर्तते। तेन भ्रातृपदेन स्वश्रीपदेन अत्र विग्रह प्रदर्शनं भवति। तत्रैव च एकशेषस्य विधानम् अत्रेन सूत्रेण भवति। एवं पुत्रशब्देन दुहितृशब्दस्य योगः भवति। अतएव उदाहरणत्वेन भ्राता च स्वसा च इति भ्रातरौ, पुत्रश्च दुहिता च इति पुत्रौ एवं रूपेण दत्तं वर्तते। पुमान् स्त्रिया इत्यस्य सूत्रस्य अत्र अनुवृत्तिर्भवति। एवं रीत्या एतस्य सूत्रस्य अर्थः सम्पद्यते।
काशिकाकारः एतस्मिन् सूत्रे तत्र सम्यक् विचारं प्रस्तौति। सः कथयति यथा संख्यं भ्रातृपुत्रौ शब्दौ शिष्येते सह वचने स्वश्रुनेतृभ्यां स्वस्रा सह वचने भ्रातृशब्दः शिष्यते भ्राता च स्वसा च इति भ्रातरौ द्वित्रा सह वचने पुत्र शब्दः शिष्यते पुत्रश्च दुहिता च इति पुत्रौ। एवं सम्यक्तया पृथक् पृथक्तया व्याख्यानम् एतस्य सूत्रस्य काशिकाकारेण सम्यक्तया विहितम्। भगवान् भाष्यकारः अत्र किं वक्ति इति विचारणीयमस्ति। अत्र प्रथमः एव प्रश्नः उत्थापितः, यः प्रश्नः अस्माभिः उत्थाय समाहितः स एव प्रश्नः तत्र भाष्यकारेण उत्थापितः। किमर्थम् इदमुच्यते न पुमान् स्त्रियः इत्येव सिद्धम्। अर्थात अत्र पुमान् स्त्रियः इति सूत्रेणैव अत्र एकः शेषः स्यात् एतत् सूत्रं नारम्भणीयम् इत्यर्थः। आवश्यकता एव नास्ति तस्य सूत्रस्य। भाष्यकारः कथयति न सिद्ध्यति। कथं न सिद्ध्यति? तल्लक्षणश्चेदेव विशेष इत्युच्यते न चात्र तल्लक्षण एव विशेषः। तल्लक्षणश्चेत् यतो यत्र एवकारः वर्तते तल्लक्षणः स्त्रीत्वलक्षणः पुंस्त्वलक्षणः विशेषः भवेत्। सः विशेषः अत्र अस्ति किन्तु एवकारः तदपेक्षया प्रकृतिकृत अपि वैलक्षण्यं वर्तते। तो प्रकृतिकृत वैलक्षण्यस्य अधिकस्य सत्वात् पुमान् स्त्रियः इति सूत्रस्य प्रवृत्तिः न भवितुमर्हति। फलतः तदर्थम् एतत् सूत्रं वर्तते। तल्लक्षणस्य यदि विशेषः इत्युच्यते न चात्र तल्लक्षण एव विशेषः। तल्लक्षणः एव विशेषः अत्र नास्ति। यतोहि तत्र तद्भिन्न लक्षणोपि वैरूप्यं लक्षणमपि वैरूप्यमत्र वर्तते प्रकृतिकृत वैरूप्यम्। अतः पुमान् स्त्रियः सूत्रस्य प्रवृत्तिर्न भवति। अत्रापि यद्यपि भाष्यकारः कथयति तल्लक्षणे विशेषः यत् समानायमाकृतौ शब्दभेदः यत् समानायमाकृतौ शब्दभेदः भवति तत्रैव अयं तल्लक्षणः इति विशेषः प्रवर्तते। यत् समानायाम अर्थात एकापत्यत्वं नाम समानाकृति। अत्र एतस्य व्याख्यानं कैयटः कथयति एकापत्यत्वं नाम समानाकृति समानायमाकृतौ। एकापत्यत्वं केवलम् इति वृद्धियून इति सूत्र विषये एतस्य व्याख्यानं संभवति। स्त्री पुंवच्च इत्यस्यापि विषये यत् समानाकृतौ इति यत् समानायाम इति एकापत्यत्वं नाम समानाकृति इति व्यवहारः भवितुमर्हति। किन्तु पुमान् स्त्रियः इति विषये भ्रातृपितृसुहृद्नेतृभ्याम् इति विषये एतद् व्याख्यानं न रुचिकरम्। तो बाहुल्येन व्यपदेशा भवन्ति इति कृत्वा तत्र कैयटेन तथा व्याख्यातम्। अतः सर्वथा असमीचीनं तद्व्याख्यानं नास्ति इति वक्तुं शक्यते। एवं भूतः प्रश्नः यः उत्थापिता भगवता भाष्यकारेण वृद्धयो न तल्लक्षणश्चेदेव विशेषः इति सूत्रे श्रीपुंवच्च इति सूत्रे पुमान् स्त्रियः इति सूत्रे भ्रातृपुत्रौ स्वश्रुनेतृभ्याम् इति सूत्रे यत् तल्लक्षण एव विशेषः यत् समानायमाकृतौ शब्दभेदः इति यह प्रश्न एतस्य समाधानं विदति। एवं तर्हि सिद्धे सति यत् इमं योगं शास्ति तद् ज्ञापयति आचार्यः
यत्र ऊर्ध्वं प्रकृतेः स्यात् तल्लक्षण एव विशेषः तत्र एकदेशः भवति इति समाधानम्। किं तात्पर्यम् एतस्य? एवं तर्हि सिद्धे सति यत् इमं योगं शास्ति यद्यपि तल्लक्षणस्य विशेषः इत्यनेनैव सर्वं समाहितं भवति, फलतः तथापि प्रकृतेः यत्र प्रकृतेः ऊर्ध्वं प्रकृतिकृत यत् सारूप्यम् अस्ति तत ऊर्ध्वं कुत्रापि अपत्य प्रत्यय कृतं वैरूप्यं क्वचित् स्त्रीत्व पुंस्त्व कृत वैरूप्यं क्वचिच्च तत्तत शब्द स्वरूपमादाय तत्कृत वैरूप्यं यद् वर्तते तल् लक्षणः एव विशेषः उक्तः वर्तते तादृशः तत्र एकदेशः भवति। तत्र एकदेशस्य तत्र निषेधः न भवितुमर्हति। अत्र कैयटः एतस्य व्याख्यानं विदधाति यत्र एका प्रकृतिप्रत्ययः अन्यत्तु वैरूप्यं यत्र प्रत्यय प्रकृतिः एका वैरूप्यम् अन्यद् भवति तत्र एकशेषः भवति इत ऊर्ध्वम् इत्यतः। तदानीं सर्वनित्यम् इत्येतद् वर्जयित्वा सर्वत्र स्वरूपाणाम् इत्यस्य अनुवृत्त्या आश्रयणात् यथोक्तार्थलाभः। तदानीं सर्वनित्यं केवलम् अत्र स्वरूपाणां विशेषयोक्तः इत्यस्य प्रवृत्तिर्न भवति, अन्यत्र सर्वत्र अनुवृत्तिर्भवति एते सर्वेषु सूत्रेषु। फलतः अत्रैव अर्थः एतत्सूत्रं लिङ्गम् एतदर्थमेव एतत्सूत्रं वर्तते। पदान्तरगम्ये तल्लक्षण विशेषे पुमान् स्त्रिया इति एकशेषो भवति। पदान्तरगम्ये पुमान् स्त्रिया इत्यत्र पदान्तरगम्येपि तत्र एकशेषः भवति। यथा गौश्चायं गौश्चेयम् इत्यादौ गावौ चरतः इत्यत्रापि तथा अन्वयः भवति। किन्तु अत्र गौश्चायं गौश्चेयम् इत्यत्र पुमान् स्त्रिया इत्यपेक्षया स्वरूपाणि इति स्त्रीणापि भवितुमर्हति, यतोहि एकभुक्तानि स्वरूपाण्येव दृष्टानि। तथापि तत्र प्रत्युक्तत्वात् पुमान् स्त्रिया इति सूत्रेण अत्र एकशेषः करणीयः। अग्रे अत्र विचारः भवति यत् भाष्यकारः यत् कथयति एवं तर्हि सिद्धे सति यदिवं योगं शास्त्र ज्ञापयति आचार्य यत्रोर्ध्वं प्रकृतेः स्यात् तल्लक्षण एव विशेषः तत्र एकशेषो भवति। एतस्य ज्ञापनस्य प्रयोजनं किमस्ति इति प्रश्नः उच्यते। हंसश्च वरटा च कच्छपश्च तुलिश्च ऋष्यश्च रोहिश्च अत्र एकशेषः न भवति। कथं न भवति एकशेषः? यतोहि अत्र प्रकृतिकृत वैरूप्यं वर्तते। प्रकृतिकृत वैरूप्यस्य सत्त्वात् अत्र एकशेषः न भवति। तल्लक्षणश्चेदे विशेषः इत्यस्य तात्पर्यः सत्यता। पूर्वयोः योगयोः भूयान् परिहारः। पूर्वयोगयोः अर्थात् तत्र वृद्धयौना इति सूत्रस्य विषये श्रीपुंवच्च इति सूत्रस्य विषये परिहारः तत्र वर्तते। तद् पूर्वयोः इति द्विवचनस्य कथनं वर्तते। अर्थात् पुमान् स्त्रिया इत्यस्यापि चेत् क्रोडीकरणं स्यात् तर्हि पूर्वेषु योगेषु इति कथनं स्यात्। तो पूर्वयोः योगयोः इति कथनं वर्तते। अत्र द्विवचनान्तं पदं भूयान् परिहारः कः? तत्र वृद्धिवर्तलक्षणस्य विशेषः इति सूत्रः इति सूत्रं स्त्रीपुंवच्च इति सूत्रे प्रवर्तते। फलतः तत्र गोत्रं यूना इति तावत् वृद्धो यूना इति गोत्रं यूनेति तावत् यावत् ब्रूयात् गोत्रं यूना इति कथनीयं स्यात्।
किन्तु उक्तं किं वर्तते वृद्धो यून अत्र गोत्रं यून इति कथनं कथं नास्ति तत्र गोत्रं यून इति कृते सति तत्र सर्वोपि परिहारः भवितुम् अर्हति पूर्वसूत्रे गोत्रस्य वृद्धम् इति संज्ञा क्रियते पूर्वसूत्रे इत्यस्य किं तात्पर्यं पूर्वाचार्यकृत सूत्रे व्याकरणे तत्र अपत्यमन्तरहितं वृद्धम् इति पौत्रप्रभृतेः अपत्यस्य वृद्धसंज्ञा कृता वर्तते अतः वृद्धशब्देन अपत्यप्रभृतीनां ग्रहणं भवति इति कृत्वा गोत्रं यूना न कृतः वृद्धयून इति कृतः इति तावत् विचारः समाधानं च भगवता भाष्यकारेण दत्तम् इत्थं भूयान् विचारः अप्रोवि वर्तते यस्मिन् एतस्मिन् सूत्रे तस्य विचारः श्वः भविता भवतः सर्वान् प्रणम्य अद्य अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।